श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। अधीष्टे पादुका सा मे यस्याः साकेतवासिभिः अन्वयव्यतिरेकाभ्याम् अन्वमीयत वैभवम्। अधीष्टे पादुका सा मे यस्याः साकेतवासिभिः अन्वयव्यतिरेकाभ्याम् अन्वमीयत वैभवम्। मोचितस्थिरचरान् अयत्नतः कोसलाञ्जनपदानुपास्महे येषु कांश्चन बभूव वत्सरान् दैवतं धनुजवैरिपादुका साम्राज्यसम्पदि वदास जनोचिता त्वं रामेण सत्यवचसा भरताय दत्ता सत्वां निवेश्य चरणावनिभद्रपीठे पृथ्वीं बुभोज बुभुजे च यशो विभूतिं भोगान् अनन्यमनसां मणिपादुके त्वं पुष्णासि हन्त भजताम् अनुषङ्गसिद्धान् तेनैव नूनमभवद्भरतस्य साधोः अप्रार्थितं तदिह राज्यमवर्जनीयं रामप्रयाणजनितं व्यपनीय शोकं रत्नासने स्थितवती मणिपादरक्षे पृथ्वीं निजेन यशसा विहितोत्तरीयाम् एकातपत्रतिलकां भवती वितेने रामाज्ञया परवती परिगृह्य राज्यं रत्नासनं रघुकुलोचितमाश्रयन्ती शुद्धां पदावनि पुनर्भवती वितेने स्वातन्त्र्यलेशकलुषां भरतस्य कीर्तिं पौलस्त्यवीरवदनस्तबकावसानात् पुष्पाणि दण्डकवनेष्वपचेतुमिच्छोः रक्षाधुरं धृतवती मणिपादुके त्वं रामस्य मैथिलसुता सहिते प्रचारे पादावनि प्रचलचामरबृन्दमध्ये भद्रासनास्तरगता भवती विरेजे आकीर्णदिव्यसलिले कटके सुमेरोः अम्भोजिनीव कलहायितहंसयूथा मान्ये रघुद्वहपदे मणिपादुके त्वां विन्यस्य विग्रहवतीमिव राज्यलक्ष्मीम् आलोलमक्षवलयी भरतो जटावान् आलम्ब्य चामरमनन्यमनास्सिषेवे प्राप्ते दिवं दशरथे भरते विलक्षे पर्याकुलेषु भृशमुत्तरकोसलेषु त्वं चेदुपेक्षितवती कैवा भविष्यत् गोपायितुं गुहसखस्य विभोः पदं तत् भ्रातुर्यदम्बविरहाद् भरते विषण्णे दाक्षिण्यमाश्रितवती मणिपादुके त्वम् आसीदशेषजगतां श्रवणामृतं तत् वाचालकाहळसहं बिरुदं तदा ते राज्यं तदा दशरथादनुरामतः प्राक् बिभ्राणया चरणरक्षिणि वीतखेदं तुल्याधिकारभजनेन बभूव धन्यो वंशस्त्वयाम्ब मनुवंशमहीपतीनां वर्षाणि तानि वृषलो न तपांसि तेपे बालो न कश्चिदपि मृत्युवशं जगाम राज्ये तवाम्ब रघुपुङ्गवपादरक्षे नैवापरं प्रतिविधेयमभूत् प्रसक्तं विश्वं त्वदाश्रितपदाम्बुजसम्भवायां यस्यां प्रतिष्ठितमिदं मणिपादरक्षे आसीदनन्यशरणा समये यथावत् सापि त्वया वसुमती विहितप्रतिष्ठा प्रायेण रामविरहव्यतिता तदानीम् उत्सङ्गमाश्रितवती तव राज्यलक्ष्मीः तामेव देवि ननु जीवयितुं जलार्द्राम् अङ्गीचकार भवती भरतोपनीतां वीरव्रतप्रणयिनि प्रथमे रघूणां प्राप्ते चिराय भरते व्रतमासिदारं त्यक्त्वा पदावनि तदा विविधान् विहारान् एकासिकाव्रतमपूर्वमवर्तयस्त्वं काकुत्स्थपादविरहप्रतिपन्नमौनां निष्पन्दतामुपगतां मणिपादरक्षे
आश्वासयन्निव मुहुर्भरतस्तदानीं शीतैरवीजयत चामरमारुतैस्त्वां यत्र क्वचिद्विहरतोऽपि पदारविन्दं रक्ष्यं मया रघुपतेरिति भावयन्त्या निःशेषमेव सहसा मणिपादरक्षे निष्कण्टकं जगदिदं विदधे भवत्या रामं त्वया विरहितं भरतं च तेन त्रातुं पदावनि तदा यदभूत् प्रतीतं रामानुजस्य तव चाम्ब जगत्समस्तं जागर्ति तेन खलु जागरणव्रतेन अन्तःपुरे परिजनैः समयोपयातैः अभ्यर्चिता भवसि या विनयोपपन्नैः सा कोसलेश्वरपदावनि भूपतीनां सङ्घट्टनं मकुटपङ्क्तिभिरन्वभूस्त्वं प्राप्याधिकारमुचितं भुवनस्य गुप्त्यै भद्रासनं भरतवन्दितमाश्रयन्त्या मध्येऽवतीर्णमिव माधवपादरक्षे मातस्त्वयापि मनुवंशमहीपतीनां राजासने रघुकुलोद्वहपादरक्षे नीराजनं समभवत्समयोचितं ते श्लाघावशेन बहुशः परिघूर्णिताभिः सामन्तमौलिमणिमङ्गलदीपिकाभिः पृथ्वीपतीनां युगपत्किरीटाः प्रत्यर्थिनां प्राणितुमर्थिनां च प्रापुस्तदा राघवपादरक्षे त्वदीयमास्थानिकपादपीठं प्रणम्य रङ्गेश्वरपादरक्षे दूरोपनीतैरुपदाविशेषैः सभाजयन्ति स्म तदा सभायाम् उच्चैस्तराम् उत्तरकोसलास्त्वाम् अपावृतद्वारमयन्त्रिताश्वं रङ्गेशपादावनि पूर्वमासीत् त्वया यदृच्छा सुखसुप्तपान्तं रामे वनस्थेऽपि पदं रघूणाम् अनन्यभक्तिर्मणिपादुके त्वाम् अभ्यर्चयन् दाशरथिर्द्वितीयः विकल्प्यमानः प्रथमेन कीर्त्या वन्द्यस्वयं व्योमसदां बभूव अरण्ययोग्यं पदमस्पृशन्ति रामस्य राजार्हपदे निविष्टा आस्थाननित्यासिकया निरास्तः स्वर्गौकसां स्वैरगतेर्विघातं राजासने चेद्भवति निषण्णा रङ्गेशपादावनि तन्न चित्रं यत्राधिरूढाः क्रमशः पुरा त्वाम् उत्तंसयन्ते रघुसार्वभौमाः भद्रासनं चेत् परिवृत्तमासीत् देवी क्षणं दक्षिणतो मुखं ते कथं भवेत् काञ्चनपादरक्षे रामस्य रक्षो मृगया विहारः यावत् त्वया राघवपादरक्षे जिगीषिता राक्षसराजधानी मालेवतावल्लुलिता मदान्धैः उद्यानशाखामृगयूथपैस्ते महीक्षितां राघवपादरक्षे भद्रासनस्तां भवतीं स्पृशन्तः पूर्वं तथा त्वे नियतेऽपि भूयः कल्याणताम् आनशिरे किरीटाः अनिच्छतः पाण्डरमातपत्रं पित्रा वितीर्णं मणिपादरक्षे आसीत् त्वदर्थं विधृतेन तेन छाया समग्रा भरतस्य मौलौ पादुके रघुपतौ व्यदृच्छया प्रस्थिते वनविहारकौतुकात् आधिराज्यमधिगम्यते युवाम् अक्षतं वसुमतीमरक्षतम् रघुवीरपदानुषङ्गमात्रात् परिबर्हेषु निवेशिता यदि त्वम् अधिकारदिने कथं पुनस्ते परिवारास्तव पादुके बभूवुः पुरुषार्थचतुष्टयार्थिनीनां परिषत्ते महिता वसिष्ठमुख्यैः क्रयविक्रयपट्टनं प्रजानाम् अभवत् काञ्चनपादुके तदानीं मनुजत्वतिरोहितेन शक्ये वपुषैकेन विरोधिनां निरासे अभजद्भरतादिभेदमीशः
स्वयमाराधयितुं पदावनि त्वां मगधाङ्गकलिङ्गवङ्गमुख्यान् विमतान् रन्ध्रगवेषिणः ससैन्यान् रघुपुङ्गवपादुके विजय्ये भरतः शासनमुद्वहन् भवत्याः अनितरवहनीयं मन्त्रिमुख्यैर्यदा तत् त्वयि विनिहितमासीत् सूर्यवंशाधिराज्यं रघुपतिपदरक्षे रत्नपीठे तदानीं श्रियमिव ददृशुस्त्वां सादरं लोकपालाः परिहृतदण्डकाध्वगमनं पदरक्षिणी तत् परिणतविश्वसम्पदुदयं युवयोर्द्वितयं रघुपतिरत्नपीठमधिरुह्य तदा विदधे व्यपगतवैरिभूपनिलयं वसुधावलयं प्राप्तोदया तदानीं किमपि तमस्तन्निराकरोद्भवति तनुरिव मनुकुलजनुषां प्रसवित्री रत्नपादुके सवितुः प्राप्तोदया तदानीं किमपि तमस्तन्निराकरोद्भवति तनुरिव मनुकुलजनुषां प्रसवित्री रत्नपादुके सवितुः इति श्रीकवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे अधिकारपरिग्रहपद्धतिः षष्ठी। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। अस्मद्गुरुभ्यो नमः।